श्रीवैशम्पायनौ वाच श्रुत्वा धर्मा न पावनानि च सर्वशः युधिष्ठिरशान्तवनं पुनरेवाभ्यभाषत श्रीयुधिष्ठिरौ वाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्त प्राप्नुयुर्मान शुभं को धर्मस्सर्वधर्माणां ध भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायं स्तुवन्नमस्यश्च यजमानस्तमेव च अनाधिनिधनं विष्णुर्सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरेकाक्षं स्तवैरर्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणुपापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ओम विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः पूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्व शिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूशम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशपद्मनाभो विश्वकर्मा मनुस्त्वष्टा स्थविष्ठ स्थविरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षःप्रतर्दनः पवित्रं मङ्गलं परम् रो वत्सलो वत्सि रत्नगर्भोधनेश्वरः धर्मगुब्धर्म कृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमि नेमि सत्त्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यपुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोऽपसोमपुरुजित्पुरुसत्तम विनयोजय सत्यसन्धो दशार्ह पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः जो महार्हस्वाभाव्यो जिता मित्रप्रमोदनः आनन्दोनन्दनो नन्द सत्यधर्मत्रिविक्रमः महर्षिकपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदिस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधर वेधास्वाङ्गोजित कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षपुष्कराक्षो महामना भगवान् भगहानन्दी हलायुधः आदित्यो ज्योतिरादित्यसहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवः स्पृग्ध्रिवदृग्व्यासो वाचस्पतिरयो निजः त्रिसामसामगसामनिर्वाणम् भिषजम्भिषक् संन्यासकृत् शमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गशान्तिदसृष्टा कुमुदकुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्तिनिवृतात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीपदाम्बरः श्रीधः श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रीकरश्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्ष्स्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजिदात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशय उदीर्ण सर्वतश्चक्षुरनीश शाश्वतस्थिर भूषयो भूषणो भूतिरशोक शोकनाशन अर्चिष्मानर्चित कुम्भो विशुद्धात्माविशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नोमितविक्रमः कालनेमि निहावीर शौरीशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव हरिः कामदेवः कामपाल कामिकान्तकृतागमः अनिर्दिश्य नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म कृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजामहोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णःपूरायिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिसत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूता वासो वासुदेव सर्वासुनिलयो नलः दर्पहा दर्पदो दृप्तो दुर्धरोथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशताननः एको नैकः सवहकः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णहेमाङ्गो वराङ्गश्चन्दनाङ्गधीवीरहाविषमः शून्यो घृताशीरचलश्चल अमानिमानदोमान्यो लोकस्वामी त्रिलोकधृक् सुमेधामेधजोधन्यसत्यमेधाधराधरः तेजोवृषोद्युतिधर सर्वशस्त्रभृतां वरा प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गति चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरातिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभाङ्गो लोकसारङ्ग सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुन्दर सुन्दो रत्ननाभसुलोचनः अर्को वाजसन शृङ्गिजयन्तः सर्वविज्जयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्द पर्जन्यः पावनोऽलः अमृताशोऽमृतवपुः सर्वज्ञ सर्वतोमुखः शत्रुजित शत्रुतापनः न्यग्रोधो दुम्बरोश्वत्थश्चाणुरान्ध्रनिषूदनः सहस्रार्चिसप्तजिह्वा सप्तैधासप्तवाहन अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वांशो वंशवर्धनः भारभृत्कथितो योगी योगीश सर्वकामद आश्रमश्रमणः क्षाम सुपर्णो वायुवाहन धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सत्यसत्यधर्मपरायणः अभिप्रायप्रियार्होरः प्रियकृत्प्रीतिवर्धनः विहाय स गतिर्ज्योतिषुरुचिर्हुतभुग्विभुः रविर्विलोचनसूर्यसवितारविलोचनः अनन्तो अनन्तो हुत भुग्भुक्ता सुखदोनैकदोग्रजः अनिर्विण्ण सदामर्षि लोकधिष्ठानमद्भुतः सनात्सनातनतमकपिलकविरव्ययः स्वस्तिधस्वस्ति कृत्स्वस्ति स्वस्ति, स्वस्ति, स्वस्ति भुक्स्वस्ति दक्षिणः रौद्रः कुण्डली चक्रिविक्रमी उर्जितशासनशब्दाधिकशब्दसः शिशिरसर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणां वरः विद्वत्तमो वितभयपुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरहारक्षणशान्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः चतुराश्रोगभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीसुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासप्रजागरः ऊर्ध्वग सत्पठाचार प्राणद प्राणवः पणः प्रमाणं प्राणनिलय प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तार सा पिता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहन यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभोग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यम् अन्नदम् अन्नाद एव च आत्मयोनि स्वयं जातो वैखानसामगायनः देवकीनन्दन स्रष्टाक्षितीश पापनाशनः शङ्खभृन्नन्दकी चक्रीशाङ्गधन्वा रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः